अहोबिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहं अस्तौषीत् कमलापतिम् गोविंद केशव जनार्दन वासुदेव विश्वेश विश्वमधुसूदन विश्वरूप श्रीपद्मनाभ पुरुषोत्तम पुष्कराक्ष नारायणाच्युत नृसिंह नमो नमस्ते देवाः समस्ताः खलु योगी मुख्याः गंधर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तन्नारसिंहं शरणं गतोऽस्मि वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तन्नारसिंहं शरणं गतोऽस्मि ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुतां पतिश्च चन्द्रार्कवायवग्निमरुद्गणाश्च त्वमेव तन्त्वां सततन्नतोऽस्मि स्वप्नेऽपि नित्यं जगतान्त्रयाणां स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकस्त्रिविधो विभिन्नः तन्त्वान्नृसिंहं सततन्नतोऽस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपाताशु तस्य देवस्य मूर्धनि साधु साध्विति तं प्रोचुः देवार्षिगणैः सह देवा ऊचुः राघवेण कृतं स्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः।